वंदे भक्तजनाश्रयं च वरदं वंदे शिवं शंकरं वंदे भक्तजनाश्रयं च वरदं वंदे शिवं मम दात युधिष्ठिरा प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः प्राञ्जलिः प्राप विप्रशि नाम संग्रहमादितः उपमन्यु उवाच ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं तोष्यामि नामभिः महद्भिर्विहितैः सत्यै सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवदं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम् ब्रह्म प्रोक्तै सनातनम् वक्षेहि यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्त्वं परमेश्वरम् तेन ते श्रावयिष्यामि यत्तद्ब्रह्म वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतेनापि वर्षशतैरपि यस्यादि मध्यमान्तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् काक्येन माधव किं तु देवस्य महतः संक्षिप्ताद्पदाक्षरम् शक्तितश्चरितं वक्षे प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यसुज्ञातस्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योने महात्मनः नाम्ना किञ्चित् समुद्देश्यं वक्षामव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः नाम्नां किञ्चित् समुद्देश्यं वक्षामव्यक्तयोनिनः वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां जयं कृष्ण यदुक्तं पद्मयोनिना दश नाम सहस्राणि
यान्याह प्रपितामहः तानि निर्मध्य मनसा दध्नो घृतमिवो धृतम् गिरेसारं यथा हेम पुष्पसारं यथा मधु धृतासारं यथा मन्दः तथैतः सारमद्भुतम् सर्वपापापहमिदं चतुर्वेदसमन्वितम् प्रयत्नेनाधिगन्तव्यम् धार्यं च प्रयतात्मना माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्त्याय दातव्यं श्रद्धया नास्तिकाय च नाश्रद्धदानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं सकृष्णनरकं याति सह पूर्वै सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम् यं ज्ञात्वात्यन्तकालेऽपि गच्छेत परमां गतिं पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायां ईश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपू ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप्य तेन तण्डीकृतो भवेत् स्वर्गाच्चैवात्र भूलोकं तण्डिना ह्यवतारितः सर्वमङ्गलमाङ्गल्यं सर्वपाप प्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेज शान्तानामपि यस्यान्तो द्युतीनामपि यद्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देव ऋषीणामपि यस्कृषिः यज्ञानामपि यो रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि योगी कारणानां च कारणं यतो लोकः सम्भवन्ति यतः पुनः सर्वस्य मे स्वः।
यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि यत् श्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि इति श्री शिवसहस्रनाम स्तोत्र पीठिका समाप्ता। सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतश्चाश्वतो ध्रुवः स्मशानवासी भगवन् खचरो गोचरोद्दनः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्म स्वयंभूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष केतुर्ग्रहो ग्रहपतिर्वरः चन्द्रसूर्यस्य निः केतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो नयः कर्ता मृगवानार्पणो नघः महातप घोरतप अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो महावीर्यो महारेता महाबलः सुवर्णरेता सर्वज्ञा सुबीजो बीजवाहनः दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः विश्वरूपस्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपतिर्दिग्वासाः कामयेव च मन्त्रवित् परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो बाणहस्तः कपालवान् असनी सदग्नी खड्गी पट्टसीजायुधीमः श्रुवहस्तः
स्वरूपश्च तेजस्तेजस्करो निधिः मुष्णीषी च सुभद्रश्च बुधग्रो विनतस्तदा दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजश्च बहुरूपश्च गङ्गाधारी कपर्ध्यपि त्रिजटीक्षीरवासाश्च रुद्रसेनापतिर्विभुः अहश्च रोनक्तं चरस्तिग्ममन्युः सुवर्चसः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहशार्दूलरूपश्च व्याघ्रच ृतः कालयोगी महानादः सर्वकामश्च दुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्गानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निहो निरानयः सहस्रहस्तो विजयो व्यवसायो ह्यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोर्ध्वो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधः वृक्षकर्णस्थितिर्विभुः सुतीक्ष्णदशनश्चैव महाकायो महासनः विश्वक्सेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालविते विष्णुप्रसादितो यज्ञसमुद्रो बडबामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयद्वादविते ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्तगो बली वैणवी पणनीताणि कलिकालकटं कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभाजः सर्वतोमुखः विमोचनः सुसरणो हिरण्यकवचोद्भवः मृणयो बलचारी च पहीचारी श्रुतस्तदा सर्वतूर्यनिनादी च सर्वतोद्यपरिग्रहः व्याढरूपो गुहामासी ग्रहमाली तरङ्गवित्
सह काल द्रुप्तर्मा सर्वबाध विमोचन बंधनस्य सुरेन्द्राणां युधिशत्रु विनाशनः सांख्य प्रसादो दुर्वासा सर्वसाधु निषेवितः प्रस्कंदनो विभागज्ञो अतुल्यो यज्ञभागविते सर्ववासो सर्वचारी दुर्वासा वासवो मनः हैमो हेमकरो यज्ञ सर्वधारी धरोत्तमः लोहिताक्षो महाक्षस्य विजयाक्षो विशारदः संग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहणिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपदृक् सर्वकामप्रदश्चैव सर्वदः सर्वतो मुखः आकाशनिर्विरूपश्च निपातो ह्यवसः खगः रौद्ररूपोऽंसुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियवासी उपदेशकरो करः मुनिरात्मा निरालोकः संभग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो अश्वद्वार्थकरो यशः वामदेवश्च वामश्च प्रादक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थ सिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठीभागो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्ता वाचस्पत्यो वाजसनो नित्यमाश्रित पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिन्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी निहन्ता च कालो ब्रह्मापितामहः चतुर्मुखो महालिङ्गः चारुलिङ्गस्तथैव च लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावहः बीजाध्यक्षो बीजकर्ता आध्यात्मानुगतो बलः इतिहासः सङ्कल्पश्च गौतमोऽथनिशाकरः दम्भो यदम्भो वैदम्भो वस्यो वसकरः कलिः लोककर्ता पशुपतिः महाकर्ता
तदौषधः अक्षरं परमं ब्रह्म बलवान् चक्रयेव च नीतिः नीतिः शुद्धात्मा शुद्धो मान्यो गतागतः बहुप्रसादः सुस्वप्नो दर्पणो धत्व मित्रजिते वेदाकारो मंत्रकारो विद्वान् समरमर्दनः महामेघनिवासी च महाघोरो वसीकरः अग्निज्वालो महाज्वालो यतिधूम्रो हुतो हविः वृषणः शङ्करो नित्यं वर्चस्वी धूमकेतनः नीलस्तदाङ्गलुब्धश्च शोभनो निरवग्रहः स्वस्तिदस्वस्ति भावश्च भागी भागकरो लघुः भुस्संगश्च महांगश्च महागर्भपरायणः कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां महापादो महाहस्तो महाकायो महायशः महामूर्धा महामात्रो महानेत्रो निशालयः महान्तपो महाकर्णो महाष्टश्च महाहनुः महानाशो महाकम्भुर्महाग्रीव श्मशानभाक् महावक्ष महोरस्थोह्यन्तरात्मा मृगालयः लम्बनो लम्बितोष्ठस्य महामायः पयोनिधिः महादन्तो महादंष्ट्रो महाजिह्वा महामुखः महानभो महारोम महाकेशो महाजटः प्रसन्नश्च प्रसादश्च प्रत्ययो गिरिसाधनः स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः गण्डली मेरुधामा च देवाधिपतिरेव च अधर्वशेषः सामान्य ऋक्सहस्रामिदेक्षणः यजुः पादभुजो गुह्यः प्रकाशो जङ्गमस्तदा अमोघार्धः प्रसादश्च अभिगम्यः सुदस्य नः उपकारः प्रियः सर्वः कनकः काञ्चनक्षविः नाभिर्नन्दिकरो भावः पुष्करः स्तपति स्थिरः द्वादशस्त्रासनश्चाद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्माशयो भस्मगोप्त भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतः
निषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः गन्धर्वो यदिति स्ताक्षात् सुविज्ञेयः सुशारदः परस्वधायुरो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नरः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिः स कामारीः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेशो महादेवो विश्वदेवः सुरारिः अहिर्भुज्यो निराभश्च चेकितानोहविस्तथा अजैकपाक्षकापाणी त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वै श्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उषङ्गुश्च विधाता च मां धाता भूतभावनः विभुर्वन्न विभावी च सर्वकामगुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रो निनो नरः बलवांश्चोपशान्तश्च पुराणः पुण्यचं चरि कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वाशयो दर्भचारी सर्वेषां प्राणिनां पतिः देवदेव सुखासक्तः सदसत् सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरिसंश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वकुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकानि सिद्धार्थः छन्दो व्याकरणोत्तरः सिंहनादः सिंहदष्ट्रः सिंहगः सिंहवाहनः प्रभावात्मा जलत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमालीसभावनः भूतालयो भूतपति अहोरात्रमनिन्दितः वाहिता सर्वभूतानां निलयश्च विभुर्भवः अमोघः संयतो ह्यस्वो भोजनः प्राणधारणः
कृतश्च युगाधिकः गोपाली गोपतिर्ग्रामो गोचर्म वचनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गांधारश्च सुवासश्च तपःसक्तो रतिर्नरः महागीतो महामृत्यो अप्सरोगणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चरः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वातः परधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणा आषाढश्च सुषाढश्च ध्रुवोधहरिणो हरः वपुरावर्तमानेभ्यो वसुश्रेष्ठो महापदः शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः अक्षश्च हृदयोगी च सर्वयोगी महाबलः समाम्नायो समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताम्बो महार्णवनिपानविते मूलं विशालोह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागः नो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमानो महामानः शशिहरिसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिनेत्रश्च विषण्णाम्बो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुध सहः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाली च भगवान् उत्थानः सर्वकर्मणां मन्धानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहरणो महा क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वः सहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो
गुरुः सहस्रबाहुः सर्वांगः शरण्यः सर्वलोककृते पवित्रं त्रिगुण मंत्रः कनिष्ठः कृष्णपिंगलः ब्रह्मदंड विनिर्मात्मा सदग्नि पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेज स्वयंभुवः ऊर्ध्वगात्मा पशुपतिः अंतरात्मा मनोजवः चंदनी पद्मनानाग्रह सुरभ्युत्तरणो नरः कर्णिकार महास्रग्वी नीलमौलिः पिनाकभृते उमापते उमाकांतो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहास्वनः महाप्रसादो दमनः जत्रुः श्वेतपिंगलः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृते सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सर्गः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठालवा मात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजं लिंगमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणं ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुर गणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः सर्वदेवमयो चिन्त्यो देवतात्मात्मसंभवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजो मरः वीर्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोग्रवरसूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तस्तोभनो वज्री प्रासानां प्रभवो व्ययः कांतो निजः सर्गः
पवित्रं सर्वपावनः श्रृंगी श्रृंगप्रियो बभ्रुराजराजो निरामयः अभिरामसुरगणो विराम सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः व्रताधिपः परं ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्त्वेन नश्यः स्तोतम्यमर्च्यं वंद्यं च कस्प्रोष्यति जगत्पतितं भक्त्या त्वेवं पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमं ब्रह्मपरं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्यमीशानां परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामित तेजसः शयाना जाग्रमाणश्च प्रजन्नुपविशस्तदा उन्मिषन्निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वतः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तः स्तूयमानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः अनन्या सर्वभावतः भाविनः कारणं चास्य सर्वमुक्तस्य सर्वदा एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते निर्विघ्ना निर्मलारुद्रे भक्तिरव्यभिचारिणी तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणा येन यान्ति परां सिद्धिं तद्भावगतचेतसः
ये सर्वभावानुगताः प्रपद्यन्ते महेश्वरम् प्रपन्नवश्च नो देवः संसारात् तां समुद्धरेत् एवमन्ये विकुर्वन्ति देवा संसार मोचनम् मनुष्याणां हृदे देवं नान्याशक्तिस्तपोबलम् इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृत्तिवासास्तुतः कृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्मा स्वयमधारयात् गीयते च स बुद्धेत ब्रह्मा शङ्करसन्निधौ इदं पुण्यं पवित्रं च सर्वदा पापनाशनम् योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा एवमेतत् पठन्ति एकभक्त्या तु शङ्करे यागतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तथा स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्जमेकं चरेद्भक्तः प्राप्नुयादीक्षितं फलम् एतद्रहस्यं परमम् ब्रह्मणो हृदि संस्थितम् ब्रह्मा प्रोवाच शक्त्राय शक्रः प्रोवाच मृत्यवे मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं विभागमत् महता तपसा प्राप्तं तण्डिना ब्रह्मसद्मने तण्डिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेय नाचिकेतोभ्यभाषतः मार्कण्डेयान् मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवं दद्याम्यविश्रुतं स्वर्गमारोग्यमायुष्यं धन्यं वीरेण सम्मितम् दानवा यक्ष राक्षसाः पिशाचाया तु धाना वा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् अभग्नयोगो वर्ष्यं तु सोऽस्वमेध फलं लभेत् सोऽस्वमेध फलं लभेत्